कालिदास महाकवेः। अस्माकं भारतदेशस्य जातीयकविः महाकवि कालिदासः। भारतीयतां ज्ञातुं केवलं तस्य ग्रन्थाः एव सहकारिणी भवन्ति, अन्यत् शरणमेव नास्ति। भारतीयतां ज्ञातुं किमर्थमिति चेत् इदानीं भारतीयता नाममात्रं वर्तते। वेषेण वयं न भारतीयाः, भूषणैश्च वयं न भारतीयाः। तिलकं नास्ति चेत् भारतीय एव न भवति। संस्कारः न भवति चेत् सः भारतीय इति वक्तुमेव न शक्यते। वस्त्रमपि तदेव। अतः भारतीयता नाम किं, कथं भारतीयेन भवितव्यम् इति ज्ञातुं केवलं कालिदासग्रन्थाः एव तत्र उपकारं कुर्वन्ति। कति कालिदासेन लिखितानि इति चेत् 7। 2 खण्डकाव्ये, 2 महाकाव्ये, 3 नाटकानि। खण्डकाव्ये नाम अल्पकाव्ये, आकारेण विषयेन च। ऋतुसमाहारं संहारः इति न वक्तव्यं, ऋतुसमाहारः। षड्ऋतूनां समावेशः एकस्मिन्नेव काव्ये वर्तते इति ऋतुसमाहारः। मेघसन्देशः। भार्यया वियुक्तः यक्षः मेघेन भार्यां प्रति सन्देशं प्रेषयति, अतः मेघसन्देशः। एतौ 2 खण्डकाव्ये। नाटकेषु मालविका अग्निमित्रम्। अग्निमित्रः चारित्रिकराजा। अग्निमित्रः न, श्रीकृष्णोऽपि चारित्रिकः, युधिष्ठिरः अपि चारित्रिकराजा, श्रीरामोऽपि चारित्रिकराजा। इदानीं हेतूनि तत्र प्रमाणानि प्रदर्शयित्वा एतत् संस्थापितं यत् श्रीरामः अत्र जन्म नीतं। श्रीरामः आसीत्, यदा गान्धी आसीत् तथैव श्रीरामः अपि आसीत्, तथा श्रीकृष्णः अपि आसीत्। चारित्रिकं तत्, नाट् मैथलाजिकल्, काल्पनिकं न। श्रीरामकाले वाल्मीकिः श्रीरामेण साकम् अवसत। तत् दृष्ट्वा वाल्मीकिना रामायणं लिखितं, दृष्ट्वा लिखितं। तथैव वेदव्यासः अपि श्रीकृष्णसमकालिकः। पाण्डवकौरवैः साकं, पाण्डवकौरवयोः मूलपुरुषः एव जनकस्थानीयः वेदव्यासः। यत् सञ्जातं तत् दृष्ट्वा चरित्रं लिखितं, रामायणं चरित्रं, महाभारतं चरितं। तत्र यत् लिखितं तत् सर्वम् इदानीं भारतदेशे सम्प्राप्यते। श्रीरामस्य जन्म अयोध्यानगरं, तदनन्तरं तत्रतः 14 वर्षाणि यावत् भारतदेश अरण्येषु सर्वत्र भ्रमणं। तत्र वर्तन्ते प्रमाणानि वर्तन्ते। तथैव धर्मराजस्यापि इन्द्रप्रस्थः कौरवैः हस्तिनापुरं, द्वेषो मास्तु इति कौरवानां कृते इन्द्रप्रस्थः नूतनतया निर्मितः। ते लाक्षागृहे अपि दुर्योधनः दाहयितुं प्रयत्नं कृतवान्,
लाक्षागृहमपि इदानीमेव गत 2-3 दिनेषु पूर्वं कोर्ट जड्जमेंट दत्तं 35 वर्षेभ्यः तत्र वाग्वादः हैन्दवाः कथयन्ति एतत् लाक्षागृहम् अस्माकं भारत सम्बद्धि एतत् धर्मराज सम्बद्धि एतत् तावत्पर्यन्तमेव महम्मदीयाः तत्र कब्रिस्तान् कृत्वा अस्माकमिति ते कथयन्ति तत्र प्रमाणानि सर्वाण्यपि प्रदर्शयित्वा उच्चन्यायालयेन तत्र जड्जमेंट दत्तं लाक्षागृहं हैन्दवानां कृते तत्र यद्यत् संजातं महाभारते रामायणे तत् स्थानानि लभ्यन्ते किन्तु उपरि मोगल अनन्तरं किमपि तत्र निर्माणं कृतम् एकमागतम् एतावत्पर्यन्तं द्वितीयम् आगमिष्यति तृतीयमपि आगमिष्यति किमर्थमित्येत् तत् वास्तविकम् उपरि तैः इम्पोस् कृतं तत् निष्कासनीयं सत्यमागन्तव्यं वास्तविकं सत्यं तत् क्रियते तथैव अग्निमित्रोऽपि चारित्रिकराजा मालविका अग्निमित्रयोः विवाहकथां प्रेमकथाम् आधारीकृत्य मालविकाग्निमित्रं नाटकं 5 अङ्कसहितम् अलिखत् तदनन्तरं विक्रमोर्वशीय नाटकं विक्रमः नाम कः पुरूरवः चन्द्रवंशीयः विक्रमः पराक्रमः चंद्रवंश पुरूरव ऊर्वश्योः प्रेम विवाहः संतानं तावत्पर्यन्त कथा विक्रमोर्वशीय नाटके लिखितम् विक्रमोर्वशीय नाटकं लिखन् तस्मिन्नेव समये कुमारसम्भवं समकालिको एतौ द्वावपि एकेन हस्तेन विक्रमोर्वशीयम् अन्येन हस्तेन कुमारसम्भवम् तदनन्तरं परिपक्वः इदानीं कालिदासः ऋषिः तदनन्तरम् अभिज्ञानशाकुन्तलनाटकं रघुवंशमहाकाव्यं नीतिं प्रबोधयन् समाजाय किमपि उपयोगकरं मनोरंजन मात्र ही नहीं है काव्य का समाज को उपदेश होना चाहिए केवलं मनोरंजनं काव्यस्य प्रयोजनं नास्ति नाटकस्यापि प्रयोजनं नास्ति तद् भवत्येव किन्तु यस्य पठनेन यस्य दर्शनेन सः उन्नतमानवः भवेत् पठनात् पूर्वं सामान्यः पठनानन्तरं सः महर्षितुल्यः समीचीनं सः साधुः भवेत् सत्पुरुषः भवेत् तत् उत्तमसाहित्यस्य प्रयोजनं भवति तत् अस्माभिः रघुवंशे अभिज्ञानशाकुन्तले च द्रष्टुं शक्यते गतवारे अस्माभिः रघुवंशं पठितं कुमारसम्भवम् अद्य वयं पठामः कुमारः नाम कुमारस्वामी एकः एव वर्तते कुमारस्वामी सुब्रह्मण्यः स्कन्दः कार्तिकेयः षण्मुखः सेनानीः अग्निभूः अग्नेः उत्पन्नः इत्यादि नामानि तस्य सन्ति
देवसेनायाः अध्यक्षः वल्ली देवसेना ब्रह्मचारी इति केचन कथयन्ति। नाना तस्य द्वे भार्ये स्तः वल्ली देवसेना इति अस्माकं सिकंदराबाद गणेश देवस्थाने तत्र द्रष्टुं शक्यते। तदैव गणपतिः अपि ब्रह्मचारी न सिद्धिबुद्धि वर्तते इति। तदैव अय्यप्पस्य अपि द्वे वर्तेते। आञ्जनेयः अपि सुवर्चला वर्तते इति तत्र लिखितं वर्तते। तादृश देवालयानि अस्माभिः दृश्यन्ते। कुमारः नाम कुमारस्वामी। अस्य काव्यस्य नामकरणं कुमारसम्भवः इत्युक्तम्। कुमारजन्म, कुमारस्वामिनः जन्म। महाकाव्ये कति सर्गाः सन्ति इति चेत् 17 सर्गाः तत्र दृश्यन्ते। सप्तदश सर्गान्तं कथा तु कुमारस्वामी विजयः तारकासुरवधं करोति तावत्पर्यन्त कथा वर्तते। किन्तु नामकरणं तु कुमारसम्भवम् इत्युक्तम्। यदि एकेनैव 17 सर्गात्मकं काव्यं लिखितं चेत् कुमारविजयम् इत्येव नामकरणं कुर्यात्। किन्तु कुमारसम्भवम् इत्येव नामकरणं कृतं। नाम कुमारसम्भवपर्यन्तमेव कथा महाकविकालिदासेन लिखिता वा? अत एव व्याख्यानचक्रवर्ती मल्लिनाथसूरिरपि अस्माकं तेलंगाणा कोल्चारं कोलाचलं नाम कोल्चारम् इति मेदक् जिल्लायां वर्तते। तस्य जन्मस्थानम् अत्र स्तः तेलंगाणा। तेन व्याख्यानं लिखितं केवलं 8 सर्गाणां कृते एव। तत्र वर्तन्ते 17 सर्गाः। व्याख्यानं तु 8 सर्गाणामेव कृतं। नामकरणं च कुमारसम्भवं नाम 8 सर्गकथेनैव कुमारजन्मपर्यन्त कथा ज्ञायते। अतः तदेव तस्य भवेत्। वाल्मीकिरामायणेपि वाल्मीकिना केवलं 6 काण्डाः एव लिखिताः। युद्धकाण्ड अनन्तरम् अयोध्या पुनरागमनं, सीताराम पट्टाभिषेकः, कथा समाप्ता। तदनन्तर कथा येन केन लिखित्वा तत्र प्रक्षिप्ततया तथैव अस्मिन्नपि तथा भवेत् इति विमर्शकाणाम् अभिप्रायः। सर्गानुसारि कथा तु प्रथमसर्गः हिमालयपर्वत वर्णनेन आरभ्यते। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। पर्वतानां राजा हिमालयः भारतदेशस्य संरक्षकः सः। विदेशीयः तत्र उपरि गत्वा आगन्तुं न शक्यते इति सैनिकैव तत्र भारतदेशस्य रक्षां करोति हिमालयः इति हिमालयपर्वतवर्णनादेव कुमारसम्भवमहाकाव्यम् आरभ्यते। तत्र 20 श्लोकाः
హిమాలయ వర్ణనం 20 స్టాంజాస్ కేవలం హిమాలయ పర్వత వర్ణనం. తదనంతరం తస్య పత్ని మేనా, మేనా ఇది మేనా హిమవంతుని భార్య. తదనంతరం తయోః ఏకః పుత్రః మైనాకः సుందరకాండే ఆగమిష్యతి. మైనాకः మేనాయాः పుత్రः మైనాకः. తదనంతరం పుత్రీ జగన్మాత జగజ్జననీ యదా దక్షేణ నిందా కృతా పరమేశ్వరస్య తదా శరీరం అత్యజత్. సైవ ఇదానీం పార్వతీ రూపేణ మేనా హిమాలయ దంపత్యోః పుత్రీ రూపేణ జనిం ప్రాప్తవతి. దినే దినే ప్రవర్ధమానా సతి శుక్లపక్ష చంద్రలేఖేవ సా 16 వర్ష వయసి సంప్రాప్త. తత్ర శివః వర్తతే. ఇదాनीं గౌరీ నాస్తి. దక్షయజ్ఞ శరీరం త్యక్తవతి. దక్షయజ్ఞ శరీరం త్యక్తవతి. తదా అపి శివః తస్యాః అస్థిపంజరం నీత్వా ఏనాం నచ్చజామి మమ పత్ని యశ మమ అస్తిత్వం అస్యాః అధీనం ఇది తాం శరీరం నీత్వా సర్వత్ర భ్రమతి స్మ. తదా విష్ణునా సుదర్శన చక్రేణ ఏకేనైవ ఉమాయాः శరీరోపరి సుదర్శన చక్రం త్యక్తం. తేన తస్యాः శరీరः ఖండఖండతయా సర్వత్రాపి పతితం. తదేవ 18 శక్తిపీఠాని సంజాతాని ఇది. అత్రాపి సమీపే एव वर्तते అలంపురే జోగులాంబ. శ్రీశైలే భ్రమరాంబ, ద్రాక్షారామే మాణిక్యాంబ. एवं रूपेण सुदर्शनचक्रेण 18 विभागाः विष्णुना कृतं तस्याः दग्धशरीरमेव. किमर्थमित्येतत् शिवः तां त्यक्तुं शरीरं दग्धशरीरमपि त्यक्तुं नेच्छति. सः तस्याः मोहं निर्मूलयितुं तस्याः शरीरः 18 खण्डानि कृतानि. यत्र यत्र तानि शरीरखण्डानि पतितानि तान्येव 18 शक्तिपीठानि. 18 शक्तिपीठानि कामाख्या अस्सां मध्ये अत्र प्रसिद्धा वर्तते. एकैक अवयवः यत्र यत्र पतितः तत्र तत्र शक्तिपीठः आगतः. इदानीं सैव गौरी जगन्माता जगज्जननी पार्वती रूपेण मेना हिमालययोः पुत्रीत्वेन उत्पन्न 16 वर्ष वयसि वर्तते. परमेश्वरोऽपि यद्यपि उमायाः शरीरं विष्णुना पातितं सुदर्शनचक्रेण, किन्तु मेधायां तस्याः चित्रं वर्तते. तत्कथा निवारयितुं शक्यते
दृश्यते तत्शरीरं निवारयितुं शक्यते। मेधायां स्थितं मनसि स्थितं चित्रं सुदर्शनचक्रेण निवारयितुं शक्यते वा? शिवस्य मनसि केवलं सा उमा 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 मम निन्दां किञ्चित् श्रुत्वा पितरमपि तस्य समीपे एव शरीरं त्यक्तवती। त्यागशीला सा। तादृशीं विस्मर्तुं शक्यते वा शिवस्य? येन केन प्रकारेण पुनः तया एव मम विवाहः भवतु, तामेव अहं प्राप्स्ये। तदर्थं तपः करोमि। मम तपसः एकमेव लक्ष्यं, मम सहधर्मचारिणी उमा पुनः आगच्छतु, मया सह विवाहं भवतु। तदर्थं तपः कर्तुं योग्यस्थानं कुत्र वर्तते? उन्नतस्थानम् अपेक्षितं। गृहे कर्तुं शक्यते, किन्तु तीर्थस्थलेषु तत् द्विगुणितं भवति, डबल्ड। गृहे 1000 जपं क्रियते चेत् तत्र केवलं 500 तत् समानं भवति। तत् प्लेस् व्याल्यू तीर्थक्षेत्रस्य। तदपि गिरौ उन्नते देशे तपः क्रियते चेत्, अधस्थाने तपः क्रियते चेत् भूम्याकर्षणशक्त्या भूमिः शक्तिं नयति। यदि पर्वतोपरि, तदा भूमिः नीचे कुत्र बहु अधस्तात् वर्तते, सा तस्य शक्तिं नीतुं न प्रभवति। इति पर्वते तपः करणीयम्। तत्रापि प्रथमं दर्भाः, कुशाः, दर्भाः, तदनन्तरं तस्य उपरि व्याघ्रचर्म, तदनन्तरम् एकं वस्त्रं, तस्मिन् उपविश्य, वीरासने उपविश्य यदि तपः क्रियते चेत् कुण्डलिनी चक्रं, कुण्डलिनी शक्तिः उद्बुद्धा भवति। कुण्डलिनी शक्तिः सर्पाकाररूपेण भवति, मूलाधारचक्रे भवति। तस्याः उन्नयनं करणीयम्। सा शक्तिः सर्परूपेण मुखे पृच्छं स्थापयित्वा स्थिता भवति। तम् उत्थाप्य मूलाधारचक्रात् किञ्चित् उपरि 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 सहस्रारचक्रं, तदनन्तरं भ्रुवोः मध्ये, तदनन्तरं ब्रह्मरन्ध्रपर्यन्तं नेतव्यं। प्राणायामेन क्रियते चेत् तस्य उद्बोधः भवति, तदनन्तरं ब्रह्मरन्ध्रपर्यन्तं गच्छति। ब्रह्मरन्ध्रपर्यन्तगमनेन भगवता सह संयोगः भवति, आत्मपरमात्मसंयोगः। शिवोऽपि अचिन्तयत् एतादृशतपसः उत्तमं स्थानं किं? हिमालयपर्वतः एव। आगतवान् सः, हे हिमालय, अहमत्र तपः कर्तुं क्रियताम्। तत्र तपः क्रियते चेत् क्षुद्बाधा न भवति, पिपासा बाधा न भवति, शरीरस्य रोगाः न सम्भवन्ति। प्यूर् एर्, प्यूर् वाटर्, प्यूर् फुड्, आहारशुद्धौ सत्त्वशुद्धिः। शुद्धाहारसेवनेन
शुद्धविचाराः आगमिष्यन्ति। अपवित्र अन्नखादनेन दुष्टबुद्धयः आगमिष्यन्ति। आहारशुद्धौ सत्त्वशुद्धिः। अस्य प्रवर्तनं शुद्धं चेत् तस्य बुद्धिरपि समीचीना भवति। अतः शिवः हिमालयपर्वतम् आगत्य तपः कर्तुं तदा हिमालयः अचिन्तयत् मम दुहिता विवाहयोग्या वर्तते, यदि एतादृशं महादेवं सेवति चेत्, सेवा क्रियते चेत् तस्य आशीर्वचनेन शीघ्रमेव कल्याणप्राप्तिः, तत्रापि अनुरूपभर्तृप्राप्तिः भवति इति कृत्वा हे पार्वती तत्र स्थित्वा त्वया सेवा करणीया इति सेवायां नियुक्ता पार्वती। एतत् प्रथमसर्गः। प्रथमसर्गे एतदेव वर्तते। तदनन्तरं द्वितीयसर्गः तारकासुरेण पीडिताः देवाः सर्वे देवराजम् इन्द्रं गत्वा हे इन्द्र, तारकासुरः राक्षसः अस्मान् पीडयति, अतः तस्य हत्या क्रियतां, निर्मूलनं क्रियताम्। तथा इन्द्रः उक्तवान् न मया कर्तुं शक्यते, ब्रह्मणा वरं प्राप्तवान् सः, सोऽपि तपः कृतवान्। तदा ब्रह्मा आगत्य हरे तारकासुरा किं वरम् अपेक्षसि? तदा उक्तवान् मम मरणमेव न भवतु, चिरञ्जीवित्वं। तदा ब्रह्मा उक्तवान् प्रकृतिनियमः, प्रकृतिनियमस्य रक्षा करणीया भवति। प्रकृतेः नियमात् अधिकतया विष्णुः अहं ब्रह्मा न भवन्ति। प्रकृतेः अधीनाः वयं। यः जातः इति चेत् तस्मिन्नेव दिने तस्य फाले, नाम यदा औषधं निर्माणं कृतं तस्मिन्नेव दिने एक्स्पैरी डेट् आल्सो निर्णीयते। एतद् औषधम् एतावत् कालपर्यन्तमेव उपयोगकरम्, तदनन्तरं विषं भवति इति औषधोपरि एव तत्र एक्स्पैर्ड् डेट् अवश्यं प्रचुरणं क्रियते। तदैव यः कोऽपि जन्म लभते फालभागे ब्रह्मा एक्स्पैर् डेट् अपि लिखति। त्वं भूलोकं गच्छसि तावत्पर्यन्तमेव तत्र, तदनन्तरं डेट् आफ् एक्स्पैर्। एषः प्रकृतिनियमः। प्रकृतिनियमात् परे यः कोऽपि न भवति। अतः एतत् त्यक्त्वा अन्यं वरं, तदा सः चिन्तितवान् एतादृशमेव वरम् अन्यवाक्येन कथयामि, चिरञ्जीवित्वमेव मरणराहित्यमेव, किन्तु वाक्यानि अन्यत्। एतावत्पर्यन्तं मया पासिटिव् रूपेण मम मरणं मास्तु इति उक्तम्। इदानीं तदा न, इदानीं तु परमेश्वरः वर्तते, तस्य पत्नी मृता, तयोः सन्तानं एकः एव वर्तते, भार्या एव नास्ति, सन्तानं कथं भवति? अतः हे ब्रह्मदेव, परमेश्वरपुत्रेण मम मरणं भवतु, न अन्यैः। नाम
परमेश्वरः भार्याहीनः, भार्यायां तस्य अनुरागः तादृशः स्वप्नेपि अन्यां स्त्रियं न काङ्क्षति, विवाहं न करोत्येव, तादृशी दृढप्रेमा वर्तते। तस्य विवाहः एव न भवति चेत् पुत्रः कथं भवति? अतः मम मह्यं वरं दीयतां केवलं परमेश्वरपुत्रेण नान्येन मारयितुं तथा ब्रह्मा वरं दत्तवान्। हे देवाः, इन्द्रः अकथयत्, नास्माभिः कर्तुं शक्यते केवलं कैलासपतिः। सः भार्याहीनः, तस्य विवाहः कदा, पुत्रोत्पत्तिः कदा, सः पुत्रः 16-20 कदा भवति, सः सेनाधिपतित्वेन नियुक्तः तदनन्तरम् इति चिन्तयित्वा इदानीम् एकं करणीयं। परमेश्वरः कुत्र वर्तते? हिमालये वर्तते। तस्य भावी पत्नी कुत्र वर्तते? यदा ब्रह्मा एकं सृजति तस्मिन्नेव समये किञ्चित् न्यूनतया एकस्मिन् वर्षे, द्विवर्षे, त्रिवर्षे तस्य अनुरूपां भार्यामपि सृजति। तत्तु ज्योतिषाधारेण गणनां कृत्वा ज्ञातुं शक्यते। अतः एतस्य शिवस्य भावी पत्नी कुत्र वर्तते? अरे, सापि तत्रैव वर्तते, हिमालये एव। हिमालयस्य पुत्री एव। नायकः अपि हिमालय पर्वते वर्तते, नायिका च तत्रैव वर्तते। किं करणीयं? विवाहः करणीयः। खतम हो गया, संजातं। नायिका वर्तते, नायकः वर्तते, अनुरूप वयसि वर्तन्ते, विवाह योग्य वयः तेषां वर्तते। द्वावपि सुन्दरो वर्तते, सुन्दरेश्वरः। शिवः नाम सुन्दरेश्वरः। सा तु सुन्दरी, सुन्दरी सुन्दरो। केवलं द्वयोः मेलनं करणीयं, तदेव। मेलनकर्ता कः? सः एव मन्मथः। स एव समर्थ इति मन्मथम् आहूतवान् इन्द्रः। आगतः मन्मथः। आगतं मन्मथं दृष्ट्वा गौरवमर्यादां दत्त्वा, हे मन्मथ, त्वयैव उपकारः करणीयः। लोककण्टकस्य तारकासुरस्य निर्मूलनं केवलं त्वया यदि तयोः मेलनं क्रियते चेत् तयोः पुत्रेण निर्मूलनं कर्तुं शक्यते। अतः एतत् करणीयं भवता इत्युक्तवान्। मन्मथः उक्तवान्, मम जाब्, मम कर्मैव तदैव। नायकां द्वयोः संयोगः करणीयः, तदैव मम वर्क्, मम धर्मः तदैव। तदर्थमेव अहं सृष्टः भगवता। अवश्यं करोतु। कुत्र वर्तते? तयोर्नाम किम्? अड्रेस् उक्तवान्। सुन्दरः, सुन्दरी, केर् आफ् हिमालय, तत्रैव वर्तन्ते। प्रत्यहं मिलन्ति, किन्तु तादृशी भावना नास्ति। तत् त्वया करणीयम्। इदानीमेव करोमि इति रतिं स्वभार्यां, हे रते, आगम्यताम्, अस्माकम् आगतं वर्क् आगतम्, अधिकं वर्क् आगतं, तया सह सहाय्यं करणीयं। हे वसन्ता, त्वया अवश्यम् आगन्तव्यम् इति मन्मथः रतीदेवीं वसन्तं मन्त्रिणं च नीत्वा हिमालयम् आगतवान्। द्वितीयः सर्गः समाप्तः। इदानीं तृतीयः सर्गः हिमालयवर्णनम्। यदा मन्मथः आगतः, वसन्तः, वसन्त ऋतुः आगतः, ऋतुराजः। अन्ये ऋतवः, वसन्तस्तु ऋतुराजः।
जीर्णानि वृक्षाण्यपि पुनः तत्र चिगुरिंचडं पल्लवानि तत्र आगमिष्यन्ति, पुष्पाणि आगमिष्यन्ति, फलानि आगमिष्यन्ति, सर्वं वातावरणम् आह्लादकरं भवति। समशीतोष्णकालः, न अधिकं शैत्यं न अधिकम् औष्ण्यम्, उष्णता एयर कंडीशन, न्याचुरली एयर कंडीशन। कोकिलाः पंचमस्वरेण गानं कुर्वन्ति, भ्रमराः षड्जमस्वरेण सरस्थितेषु कमलेषु मधुपानं कुर्वन्तः गानं कुर्वन्ति। वने चरन्तः हरिणाः इतस्ततः भ्रमन्ति, गजाः स्नानार्थं सरस्सु आगमिष्यन्ति। कीदृशी प्रकृतिः! मन्मथः आगतः, वसन्तः आगतः, रति आगतः, फुल फ्लेड्ज्ड, ट्रांसफॉर्म्ड इनटू हिमालय नाउ, full of Sringara rasa, fully blossomed. यत्र कुत्रापि पश्यते चेत् पुष्पमयी लता, फलमयं वृक्षं, कोकिलानां गानं, प्रकृतिः संगीत मधुरा वर्तते सर्वत्र। अस्माकं शिवः वीरासने उपविश्य प्राणायामेन ध्याने निविष्टः, एकाग्रध्यानं। तस्य सहस्राक्षकमलम् एकैकं चक्रम् उपरि नीत्वा प्राणायामेन उपरि नीत्वा ब्रह्मरन्ध्रपर्यन्तं सः नीतवान्, एकाग्रनिष्ठः। अत्र कालिदासः 7 श्लोकैः शिवस्य ध्यानमुद्रां वर्णयति। कीदृशी सा! तस्य सम्बन्धः एव नास्ति अनेन लोकेन, अनेन शरीरेण अपि सम्बन्धः नास्ति। तादृश ध्यानमार्गे प्रविष्टः सः। तस्य पुरतः नन्दी वर्तते। नन्दी परमेश्वरयोः अविनाभाव सम्बन्धः। यत्र परमशिवः भवति तस्य सेवकरूपेण, प्रमुखसेवकरूपेण, नाम नन्दी विना शिवः एव न भवति, शिवं विना नन्दी विग्रहः एव न भवति। अस्माभिः दृष्टं ज्ञानवाप्यां बृहती नन्दी वर्तते। शिवः अल्पः शिवः अपि नास्ति। मज्जीदिं तत्मुखं कृत्वा तत्र पश्यति नन्दी, बृहदाकारा नन्दी, ज्ञानवापी समीपे। शिवः तत्र अङ्गुष्ठमात्रमपि नास्ति, केवलं तत्र मस्जिद्। अत्रापि नन्दी वर्तते। अस्माकं प्रभुः तपः करोति, किमपि विघ्नं मा भवतु, एतत् मम धर्मः। 24 होराः अहम् अत्रैव स्थित्वा, क्रिमिः कीटकमपि अत्र नागच्छति। शिवस्य भङ्गं तपः सः भङ्गं न कर्तव्यमिति नियमदीक्षा सहितः नियमबद्धः नन्दी उपविष्टः। शिवस्तु शरीरेणैव सम्बन्धः नास्ति, ब्रह्मरन्ध्रं पर्यन्तं सः एतद् नीतं तत्र निमग्नः वर्तते। निर्विकल्पसमाधौ, उच्चकोटिस्थितसमाधौ सः स्थितः। प्रत्यहमपि पार्वती आगमिष्यति, फ्रेश पुष्पाणि नीत्वा प्रत्यहमपि शिवाय समर्प्यते। शिवं दृष्ट्वा तस्य नमस्कारं कृत्वा नन्दी इव सापि सेवां करोति तत्रैव स्थित्वा।
मन्मथः दृष्टवान् मम नायकः अत्र वर्तते, नायिका अत्रैव वर्तते, किन्तु तयोः हृदययोः भावः एव नास्ति। तत् मया करणीयम्। अवकाशाय यदा अवकाशः लभ्यते मम धनुः सन्नद्धं भवति। तत्र पञ्चबाणाः भवन्ति। केते पञ्चबाणाः? अरविन्दम्, अशोकञ्च, च्यूतञ्च, नवमल्लिका, नीलोत्पलञ्च, पञ्च इते पञ्चबाणस्य सायकाः। बाणाः नाम पुष्पाणि। अरविन्दं कमलम्, अशोकम् अशोकपुष्पं, च्यूतम् आम्रपुष्पं, नवमल्लिका पुष्पं, नीलोत्पलम्। एते एव मम पञ्चबाणाः। अलम् एकेनैव बाणेन तस्य मनः विचलितं करोमि। मम बाणस्य सान्निध्ये यः कोऽपि स्थातुं शक्यते वा? यदा मया बाणः लक्ष्यीकृत्य त्यज्यते, सन्यासी अपि संसारी न अवश्यं भवितव्यं। मम तादृशं कर्म वर्तते इति। ओह, हिमालयपर्वतः ब्यूटिफुल् नौ। अति प्रथममेव सौन्दर्यम् इदानीं सौन्दर्यतमं सञ्जातं। निर्झरिण्यः गानानिव प्रवहन्ति। हंसाः तत्र, मृगाः अरण्ये। कमलानाम् आमोदः, सुगन्धः, कमलेषु भ्रमराः। वाह, तादृश आह्लाद वातावरणं तत्र मन्मथेन कल्पितं वर्तते। वसन्तः फुल्ली इस् डूइङ्ग् हिस् जाब्। रतिदेवी अपि मनसि रतिम् अनुरागं प्रेरेपयितुं सापि प्रयत्नं करोति। नन्दी दृष्टवान्। किमेतत्? ह्यः पर्यन्तम् अत्र एकं पुष्पमपि नास्ति। अय्यो, एकस्मिन्नेव क्षणे सर्वाः लताः पुष्पमयाः सञ्जाताः। एतावत्पर्यन्तम् एकं फलमपि नासीत्। सर्वे जीर्णाः वृक्षाः आसन्। इदानीं तु अब्बा, एकैकस्य वृक्षस्य अनन्तफलानि, असङ्ख्याकफलानि। एतावत्पर्यन्तं सरस्सु जलं नासीत्। इदं जलं न, जलजानि कमलानि। षट्पदाः, मधुरगानम्। अरे, वसन्तः कदा आगतः? कोकिलाः पञ्चमस्वरेण गानं कुर्वन्ति। अत्र किमपि मोसं क्रियते येन केनापि। अस्मत्प्रभोः तपोभङ्गः कर्तुं यः कोऽपि अदृश्यशक्तिः प्रयत्नं करोति। जागरूकतया मया भवितव्यम् इति रोषेण, कोपेन, अरे मयि स्थिते सति मम प्रभोः यः कोऽपि विघ्नं करोति वा? अस्माकं प्रभोः महादेवस्य, परमशिवस्य, सः ध्यानमग्नः, ब्रह्मरन्ध्रपर्यन्तं सः ध्यानमार्गे निविष्टः। तादृशी, अरे, आहारं त्यक्त्वा, निद्रां त्यक्त्वा, जलं त्यक्त्वा 24 होराः परब्रह्मणि लीनः तपः करोति चेत् एवं केन क्रियते इति हुङ्कारं कृतवान्। अहमत्रैव अस्मि, यः कोऽपि आगमिष्यति चेत् तं मारयामि इति प्रकटनं कृतवान्। तद्दृष्ट्वा, तत् श्रुत्वा निष्कम्पवृक्षं, वृक्षाणि कम्पमपि त्यक्तवन्तः। No moving either, no picture, like in the picture, all the trees are immovable now. Pakshinah api maunam, kokilah api विस्मृतवन्तः। गानं मुखमेव नास्ति तेषां कृते।
नन्दी तादृशरूपेण भयङ्कर आज्ञां हुङ्कारं कृतवान्। किन्तु मन्मथः धैर्ययुक्तः, अत्र नन्दी वर्तते वा, अनेन न द्रष्टव्यमिति तत्र लताः सन्ति, पुष्पाणि सन्ति, पुष्पमध्यतया यदा अयं नन्दी न पश्यति तादृशरूपेण सः शिवस्य समीपम् आगतवान्। किन्तु नन्दी जागरूकतया वर्तते, सर्वत्र इतस्ततः इतस्ततः। यदा मन्मथः आगतः तस्य प्रयत्नः आरम्भः कृतः, शिवोऽपि विचलितः सञ्जातः, विचलितः। एकवारम् अक्षिणी निमीलनं कृतवान्, यः अत्र वर्तते सः नन्दी दृष्ट्वा अहमस्मि, चिन्ता मास्तु, भवान् ध्यानं क्रियतामिति। तावत्पर्यन्तमेव पार्वती आगता, प्रत्यहमपि आगमिष्यति, किन्तु अद्य आगमने सा पार्वती नवा इव दृश्यते, हंसगमनतया आगमिष्यति। तस्याः एकैकपादन्यासः मधुरसङ्गीतमयं ध्वनिं करोति। तस्याः दूरतः आगमनेन अत्र सुगन्धः आगमिष्यति इति नन्दी अपि अक्षिणी निमीलनमपि अकृत्वा तामेव पश्यन् किमपि करोति वा एषा इति। सा आगत्य नन्दी अहं सेवां, सः उक्तवान् अत्रैव अस्ति एतत्, अहं प्रभुं पृष्ट्वा अनुज्ञां दास्यामि, यदि सः अङ्गीकरोति तदा गन्तव्यं, नो चेत् न इति। नन्दी अन्तः गत्वा, हे परमशिव, हिमालयस्य पुत्री आगता सेवां कर्तुं, आनीतव्यं वा न वा? सः भोळाशङ्करः, सः उक्तवान् यः कोऽपि भक्तः मत्कृते आगमिष्यति अवश्यम् आनीयतां, नन्दी आनीयतां। सः उक्तवान् मातः गन्तुं शक्यते, शिवेन अनुज्ञा दत्ता इति। सापि आगता। मन्मथः वौ पश्यन् कदा मम अवकाशः लभ्यते, कदा मम अवकाशः लभ्यते। सा आगता, हस्ते पुष्पाणि नीत्वा परमशिवाय समर्पयति, पादौ स्पर्शनं करोति। शिवः विचलितः सञ्जातः। ध्यानात् भङ्गः सञ्जातः। प्रसारयामाच विलोचनानि, पार्वत्याः अधरोष्टे तस्य विलोचनानि, बहुवचनम्, अस्माकं तु विलोचने केवलं महादेवस्यैव त्रीणि लोचनानि, तानि त्रीणि लोचनानपि पार्वत्याः अधरोष्टे प्रसारयामास। पुनः चिन्तयत् मम ईदृशः विकारः कथं भवति। तदा मन्मथः अस्त्रं नीत्वा एकं बाणं त्यक्तवान्। पार्वती अपि परमेश्वरम् अपश्यत्, परमेश्वरोऽपि पार्वतीम् अपश्यत्। पार्वत्याम् अनुरागः वर्तते, सा बहिः वक्तुं न शक्यते। यदा परमशिवः एव तां प्रेम्णा दृष्टवान् तदा सा अचिन्तयत् मम जन्म सार्थक्यं सञ्जातम्, मम एकमेव अभिलाषा, एकैव अभिलाषा तस्य पूरणं भवति इति सन्तुष्टा पार्वती वर्तते। परमशिवस्तु तां दृष्टवान्, किन्तु तदनन्तरक्षणे एव अहं किमर्थमत्र आगतवान्? तपः कर्तुं वा पार्वतीं द्रष्टुं वा?
मम लक्ष्यं किं किमर्थं लक्ष्यात् भङ्गः सञ्जातः मया संकल्पं किं कृतम् एतस्य कारणं कः लोककल्याणं वा भवतु किन्तु प्रथमं मम कल्याणं भवतु अरे मम पत्नी नष्टा पुत्र वर्तते पुनः एतादृशचिन्तनं वा मम कः एतत् करोति इति तत्र तृतीयलोचनेन यदा दृष्टवान् सः अन्यमपि बाणमपि त्यक्तुं सन्नद्धः दृष्टः तदा अकस्मात् तस्य तृतीयं लोचनम् उद्घाटितम् अग्निः आगता एकस्मिन्नेव क्षणे मन्मथः भस्मावशेषं भस्ममात्रशेषः मृतः इति तृतीय सर्गः तृतीय सर्गः तदनन्तरं चतुर्थः सर्गः यदा भर्ता मृतः मन्मथः मृतः तदा रतिदेवी रोदनं कुर्वन् पतिविहीनाहं सञ्जाता मम पतिं परमशिवः एव अमारयत् पार्वती परमेश्वरो मेलयितुं मम पतिः प्रयत्नं कृतवान् किन्तु एषः मम भर्तारमेव अमारयत् इति रतिविलापः इति वर्तते रतिविलापः भर्ता मृतः किमर्थं मया जीवनं मयापि जीवनं त्यज्यते प्राणत्यागः क्रियते इति तावत् दीक्षतया रतिविलापः इति चतुर्थ सर्गः तदनन्तरं पञ्चमसर्गः पञ्चमसर्गे किं वर्तते इदानीं पार्वती अचिन्तयत् केवलं तपः करणीयं तपसैव अभीष्टं लभ्यते तपः न क्रियते चेत् तपोशक्तिः नास्ति चेत् परमेश्वरं प्राप्तुमेव न शक्यते एतादृशविघ्नाः भवन्ति इति कृत्वा तपः कर्तुम् आरब्धा तपस्य अपि कठिनतमनियमः पर्णान्यपि आहारतया न स्वीकरोति अत एव अपर्णा सञ्जाता कठिनतमं तपः इति तत्र पञ्चमसर्गे तपः करोति पितरं प्रति अपि वदति मम लक्ष्यम् एकमेव तस्य पूरणं कर्तुम् अहं तपः कर्तुम् इच्छामि इति तदा मेना कथयति माता किल तपः कष्टं भवति आहारनियमः निद्रानियमः सर्वे नियमाः तत्र भवन्ति यथेष्टं स्थातुं न शक्यते व्रतपालनं करणीयम् इति मातापि वदति किन्तु सा कथयति मया तपः क्रियते अति कठिनं तपः क्रियते परमशिवमहं प्राप्नोमि इति कृतनिष्ठदीक्षा वर्तते पार्वती इति मा तपः मास्तु इति मा कथयति तदापि सा कठोरतया दीक्षां नीत्वा तपः करोति एतत् पञ्चमसर्गे वर्तते तदनन्तरं शङ्करोऽपि कपटब्रह्मचारी रूपेण पार्वतीं परीक्षितुम् आगमिष्यति एषा उपरि एव एतत् करोति वा अन्तः वर्तते वा उपरि नाटकं करोति वा अन्तर्मनसि अपि परमशिवं प्रति प्रेम वर्तते वा न वा इति ज्ञातुं कपट ब्रह्मचारी रूपेण पार्वत्याः समीपम् आगमिष्यति हे पार्वती
अत्रैव वर्तते सा सूक्तिः शरीरमाद्यं खलु धर्मसाधनम्। अत्रैव कपटब्रह्मचारी बोधयति शरीरमाद्यं खलु धर्मसाधनम्। यदि तपः कृत्वा शरीरशोषणं क्रियते चेत् धर्मः कथं लब्धुं शक्यते इति सर्वं कथयति। तव वयः अल्पः वयः, कोमलं वयः, 16 वर्षीय, कठिनं तपः कर्तुं न युज्यते। तदपि तपः अपि क्रियते चेत् सुन्दरवराय प्रयत्नं करणीयम्। अयं तु कः कुत्र वर्तते? श्मशानवासी। सर्प अलङ्काराः, जिनचर्मधारी, व्याघ्रकृतिः शरीरं, कदा कदा तदपि न भवति दिगम्बरः, तदपि तादृशेन विवाहः क्रियते चेत् पार्वती तव सुखं भवति वा? इतः पूर्वमेव एका तम् आश्रयीकृत्य वर्तते, चान्द्रमसी रेखा, चन्द्ररेखा वर्तते, सा तस्य शिरसि वर्तते। यदि त्वं गच्छसि चेत् त्वं द्वितीया भवति। लाभः कः? तस्य समीपं गत्वा किं प्राप्नोति? नागाभरणः, व्याघ्रकृतिधरः, श्मशानवासी, भस्म उद्दूलनकारः, किं सुखं लभ्यते पार्वती? सुन्दरं वरं दृष्ट्वा तेन सह विवाहं, तं वाञ्छा एतादृशं शिवं। तदा सा कथयति, अरे मूर्खा, किं कथयति? परमशिवः नाम कः? समस्त ब्रह्मांडस्य सृष्टि स्थितिलयकारकः परमशिवः। सर्वे देवाः अपि रथाभ्यां वाहनैः सह गच्छन्तः अपि परमशिवं दृष्ट्वा रथात् अधः आगमिष्यन्ति, नमस्कारं कुर्वन्ति। कुबेरोऽपि परमशिवाय नमस्कारं करोति। आशुतोषः सः सर्वेषां सम्पदप्रदाता सैव भवति इति पार्वती कथयन्, हे कपटब्रह्मचारी, एकवारम् उक्तं, किन्तु एतादृशं मा वक्तव्यम् इति कपटब्रह्मचारिणमेव सा पार्वती अस्माकं परमशिवस्तु भोळाशङ्करः सुन्दरतमः, सुन्दरः न सुन्दरेश्वरः, सुन्दराणामपि ईश्वरः सुन्दरेश्वरः। धनपतिः तस्य सकाशे यद्धनं वर्तते तादृशधने शतपर्यन्तमपि कुबेरस्य समीपे नास्ति। ऐश्वर्यं सर्वं तत्र वर्तते। तादृश परमशिवं निन्दयसि वा? तव अक्षिणी गच्छसि, त्वम् अन्धः भवति इति कपट ब्रह्मचारिणं निन्दयति। तस्य निष्ठां दृष्ट्वा, हे पार्वती, त्वां परीक्षितुमेव कपटब्रह्मचारिरूपेण अहमेव आगतः, अहं परमशिवः। तदा सा कथयति, यदि मां परिणेतुमिच्छसि चेत् मम पितृसकाशे पृच्छतां, यदि सः अनुमतिं ददाति तदैव अहं त्वां विवाहं करोमि, गम्यतां मम पितृसकाशम् इति कथयति। तत् सर्गः समाप्तः। तदनन्तरं सप्तमसर्गे सप्तऋषीन् आहूयति परमशिवः। हे सप्तऋषयः, किञ्चित् उपकारं कुर्वन्तु। भवन्तः मम प्रतिनिधिरूपेण हिमालयपर्वतसमीपं गत्वा तस्य पुत्री वर्तते पार्वती, तां याचना क्रियतां, मम कृते याचनां क्रियतां। सप्तऋषयः तत्र अरुन्धती अपि आगता सप्तऋषिः साकं।
अरुन्धतीं विना न वर्तते सा। अरुन्धतीं नीत्वैव आगतवान्। तदा परमशिवः उक्तवान्, हे मातः, एतत् कल्याणविवाह कर्मणि स्त्रियः एव निपुणाः भवन्ति। अतः यदि भर्ता तत्र किमपि नोच्यति चेत्, हे मातः, त्वया तत्र उक्त्वा तव दुहितरं परमशिवः वाञ्छति, विवाहं क्रियतामिति, हे माता इति अरुन्धतीं प्रार्थयति परमशिवः। अरुन्धत्या सहिताः सप्तऋषयः हिमालयमागत्य, मेना वर्तते, किमर्थमित्येत् कन्यायाः दानम् एतावत्पर्यन्तम् अत्रैव वर्तते इति चिन्तितं, किन्तु इदानीम् एकवारं दीयते चेत् दानं नाम अत्र सम्बन्धः एव न भवति। तादृशदानं, कन्यादानं मात्रा पित्रा च कर्तव्यं भवति। अतः यदा सप्तऋषिभिः अरुन्धती सहितैः प्रस्तावः आनीतः, तदा हिमालयः मेनायाः मुखं दृष्टवान्। तव अभिप्रायः कः? मातुः अनुमति नाम भार्यां याः मनः ज्ञात्वैव भर्ता किमपि वदेत्। अतः मेनायाः मुखं दृष्टवान्। सप्तर्षयः आगताः, किं वक्तव्यं, यस् आर् नो, अङ्गीकारः वा अनङ्गीकारो वा? तत्रैव पार्वती वर्तते। पार्वत्याः तत्र गन्तुं न शक्यते, स्थातुं न शक्यते। तस्याः विवाहः परमशिवेन सप्तर्षयः अरुन्धती कथयन्ति। तत् श्रोतव्यं वा न श्रोतव्यं वा? मम विवाहवृत्तान्तः परमशिवः अङ्गीकरोति वा न वा इति मम उत्सुकता वर्तते। तत् श्रोतव्यमिति। यदि अत्रैव स्थीयते चेत् अरे लज्जा अपि नास्ति, एवमेव स्थिता इति सर्वे निन्दन्ति इति भयः वर्तते। अतः किं कृतवती नाम, एवं वादिनि देवर्षौ पार्श्वे पितुरधोमुखी लीलाकमलपत्राणि गणयामास पार्वती। अलङ्काराणाम् उदाहरणतया एष श्लोकः दीयते। यदा सप्तर्षयः एवं वादिनि देवर्षौ पार्श्वे पितुः अधोमुखी लीलाकमलपत्राणि गणयामास पार्वती। सः अन्तः वर्तते। ఏవం వాదిని దేవర్షౌ, దేవర్షులు ఈ విధంగా చెబుతూ ఉండగా, పితుః పార్శ్వే, తండ్రి పక్కనే, అధోముఖి, తల కిందులు, ఎందుకంటే సిగ్గుతో, తన పెళ్ళి కదా, సిగ్గుతో తల వాల్చుకున్న తల కలిగినదై, పార్శ్వే పితుః అధోముఖి లీలాకమల పత్రాణి, చేతిలో ఒక లీలాకమలం ఉంది కదా, దాని యొక్క పెటల్స్ను, రెక్కలను 1 2 అని లెక్క పెడుతుంది. ఇది అవసరమా లెక్క పెట్టడం? అది వినాలి. అది వింటే ఇంత కూడా లేదా, సిగ్గు శరం ఏమి లేదా, తన పెళ్లి గురించి మాట్లాడుతుంటే ఏమైనా చెవులు ఆరగించుకు చూస్తుంది అని మళ్ళీ అంటారు అందరు. వినకూడదు. వినకపోతే మరి వాళ్ళు ఎస్ అంటారా నో అంటారా అని లోపలనేమో ఔత్సుక్యం పెరుగుతుంది. కాబట్టి ఏం చేసిందంటే మెల్లగా ఆ కమలాన్ని తీసుకుని, చేతిలో కమలం, విలాస కమలం, దాని యొక్క రెక్కలను 1 2 3 ఇక లెక్క పెడుతుంది. లీలాకమల పత్రాన్ని గణయామాస పార్వతి. అక్కడే మేనా ఉంది, హిమవంతుడు ఉన్నాడు, తల్లిదండ్రులు కూతురు యొక్క ముఖం చూస్తున్నారు. మరి ఆమె, ఎందుకంటే పెళ్లి చేసుకోవాల్సింది ఆమె కదా, ఇటు హిమాలయుడైనా కదా, మేనా అయినా, ఈ సప్తర్షులైనా, అరుంధతి అయినా వీళ్ళు ఉంటారా? వీళ్ళతో ఏం సంబంధం ఉంది? కలిపేంత వరకే వీళ్ళు. ఒక్కసారి పెళ్ళి అయిపోయి అక్షింతలు వేసారనుకో,
వీళ్ళతో వీళ్ళు, వాళ్ళతో వాళ్ళు, ఎవరి సంసారం వాళ్ళకు. కానీ ఉండేది మాత్రం జీవితాంతం. శతమానం భవతి శతాయు పురుష శతేంద్రియ ఆయుష్యేతేంద్రియే ప్రతిష్టతి. కలిసి ఉండేది. కాబట్టి మేనా హిమవంతులు ఇద్దరు తల్లి తండ్రి. ఆమె ఇట్లా లెక్క పెడుతుంటే 1, 2 అని చూస్తుంటే ఆమె ముఖం చూస్తున్నారు. నోటితో చెప్పనవసరం లేదు, లోపలి భావాలు. ఫేస్ ఇస్ ద ఇండెక్స్ ఆఫ్ థాట్స్. అంతః ఏ భావాః భవంతి తేషాం ఆదర్శ ఇవ, అద్దములో లాగా తత్ర ప్రతిబింబీ భవంతి ఏవ. అతః మేనా మాతా పరమేశ్వరశ్చ తస్యాః ముఖం పశ్యంతః ముఖం వికసితం సంజాతం. అంగీకార తస్యాః అనుమోదः వర్తతే इति अरुन्धती सहित सप्तर्षिभ्यः ये सप्तर्षयः अस्माकम् अंगीकारः वर्तते. उच्यतां परमेश्वरं प्रति शुभमुहूर्ते विवाहं कुर्मः इति. सप्तमसर्ग अन्ते पार्वती परमेश्वरयोः विवाहः वैभवोपेततया. तादृशं विवाहः न भूतः न भविष्यति. सर्वत्रापि रङ्गवल्लयः, सर्वत्रापि आम्रपत्राणां तत्र पुष्पाणां च अलङ्काराः तत्र वर्तन्ते. पुरोहिताः वेदमन्त्रान् उच्चारयन्ति, मङ्गलवाद्यानि तत्र ध्वनिं कुर्वन्ति. पार्वती परमेश्वरौ यदा शब्दः अत्र कुमारसम्भवे प्रथमं कथयति तस्यैव वागर्थाविव सम्पृक्तौ इति रघुवंशे प्रथमं यथा शब्दः अर्थम् अनुगच्छति इति कथयति. कुमारसम्भवे प्रप्रथमं कथयति. यदा शब्दः अर्थम् अनुगच्छति, अर्थः शब्दम् अनुगच्छति, अनयोः दाम्पत्योः संयोगः शब्दार्थाविव वर्तते इति कुमारसम्भवे प्रथमं कालिदासः कथयति. तस्यैव परिणतिरूपं रघुवंशे मङ्गलश्लोकतया वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ. तत्र परिनिष्ठितरूपं तत्र वयं पश्यामः. विवाहः अत्र कुमारसम्भवे नास्ति, किन्तु अन्यत्र शिवपुराणे वर्तते. विवाहं कारयितुं पुरोहितः कः? अन्यः कः? चतुर्मुखैः, पञ्चमुखैः, चतुर्मुखैः न पञ्चमुखैः वेदान् सर्वदा पठति ब्रह्मा एव अत्र पुरोहितः भवति. ब्रह्माणम् आहूतवन्तः शिव अस्माकं विवाहं क्रियताम्. ब्रह्मा आगतः, अरे विवाहार्थं गमनं नाम नूतनवस्त्रधारणं दत्त्वा गन्तव्यमिति. श्वेतवर्णः ब्रह्म, नूतनवस्त्राणि धृत्वा सः विवाहवेदीम् आगतः विवाहं कारयितुम्. नूतन विवाहकन्या पार्वती सा तत्र आगतवती. तत्र वेद्याम् एतावत्पर्यन्तं शिवं श्रुतं. ईदृशः शिवः गौरवर्णः, कदा कदा पञ्चमुखीयः भवति. सज्जोजातादि पञ्चमुखानि तस्य सन्ति. एतावत्पर्यन्तं न दृष्टं पार्वत्या. वेदीं प्रति आगतः. तत्र ब्रह्मा नूतनवस्त्राणि धृत्वा एतयोः विवाहं कारयितुं
పంచవక్త్రసహితः తత్ర శుభ్రవర్ణः శ్వేతవర్ణः సుందరः బ్రహ్మ తత్ర పురోహితం పౌరోహిత్యం కర్తుం సహ వేదిని వర్తతే. పార్వతీ చింతితవతి సజ్జోజాత వామదేవాది పంచముఖాని అపి మమ భావి పతేః సంతీతి శ్రుతం కర్పూరధౌ కరుణావతంసం శృతం మయా కర్పూర ఇవ ధవళః మమ పతిః కరుణామూర్తిః మమ పతిః ఇది పురోహితం అపశ్యత దూరత అయం భవతి వా కర్పూర గౌరః ఇది బ్రహ్మాపి అరే మమ పత్ని సరస్వతి వర్తతే అన్యాం న ద్రష్టవ్యమపి ఇత్యపి అచింతయిత్వా ఏషః అపి తాం వరః ఆగతః పరమశివః కర్పూర గౌరః కరుణావతంసః కింటు అత్ర అన్యత్ సంజాతం కిమపి ఏ బ్రహ్మదేవా కిమర్థం ఆహుతః భవాన్ పరిణయం कारयितुं పౌరోహిత్యం కర్తుం కింటు అత్ర ఆగచ్చ కిం కరోషి అతః తవ పంచమం శిరః ఖండయామి అహం. దట్స్ ఆల్. శిక్షా దాతవ్య. అపరాధः కృతः అపరాధస్య శిక్ష అవశ్యం ఇది తస్య పంచమం శిరం ఖండం కృతవాన్ త్రిశూలం నీత్వా కరుణావతంసః. किंतु दोषी विषये करुणा न प्रदर्शनीया. सत्पुरुष विषये करुणा प्रदर्शनीया. दोषी विषये अति कठिनतया व्यवहर्तव्यम्. अनेन दोषः कृतः. सा तु इन्नोसेंट बाला सा न जानाति. किंतु अयं पत्नी सरस्वती गृहे वर्तते. अत्र पौरोहित्यं कर्तुं पुरोहितः नाम पवित्रतमः व्यक्तिः. देवातु अनन्तरस्थानं तस्मै दीयते. सर्वाः आगत्य तस्य पादयोः पतन्ति, पादं स्पृशन्ति सर्वे. कीदृशेन पवित्रेण तेन भवितव्यं. किन्तु अयं मूर्खः पश्यति वा. एतादृशस्य शिक्षा दातव्या इति त्रिशूलं नीत्वा विवाह मंडपे एव तस्य नाम चतुर्दिक्षु उपरि एकमासीत्. तत् शिरं त्रिशूलं नीत्वा एवं स्थापितवान्. అన్ని కావచ్చు అది కూడా వెళ్ళలేదు. ఆయన శంకరాచార్యుల వారు చెప్పిండ్రు అంటే ఆయనే అబద్ధం చెప్పు. లేదు, భ్రమ ప్రమాదాది దోషాలు మానవులకు ఉంటాయి కానీ మహర్షులకు భ్రమ అందులో శంకర సాక్షాత్ అందులో అన్నమాట. ఆ పంచమ శిరస్సు మీరు చూడాలనుకుంటే ఇప్పటికి కూడా బద్రీనాథ్లో బ్రహ్మ కపాలము అని ఉంది. అక్కడ ఏమిటి అంటే బ్రతికి ఉన్నవాడు కూడా ఆత్మపిండం పెట్టుకోవచ్చు. తర్వాత కొడుకులు పెడతారో పెట్టరో కదా. అక్కడ ఆత్మపిండం పెట్టుకుంటే వీనికి ఉద్ధారం అవుతుంది. అది ద్రాక్ష మన బద్రీనాథ్లో ఉంది. ఇదానీమపి భవద్భిః ద్రష్టుం శక్యతే బ్రహ్మకపాలం నామ బ్రహ్మ పంచమం శిరః ఏవ. కింటు ఏతత్ కాళిదాసేన నోక్తం शिवपुराणे वर्तते. विवाहः सञ्जातः, सन्तुष्टाः सर्वे. अत्युत्तमः विवाहः इति सप्तमसर्गः समाप्तः. इदानीम् अष्टमसर्गः पोस्ट मैरेज. तत्र कालिदासः विस्मरति माता पितरौ इति. नायिका नायकौ, दट्स् आल्. मम कृते तु पार्वती नायिका, मम काव्यनायिका. परमशिवस्तु मम काव्यनायकः. नायिका नाम सौन्दर्यवती, नायको नाम उत्तमगुणवान्. तयोः विवाहः सञ्जातः. विवाहानन्तरं नायिका नायकयोः शृङ्गारम् अहं वर्णनं करोमि.
अधिकतया वर्णनं करोमि, रसराजं पोषयामि इति तयोः वर्णनं करोति पार्वती परमेश्वर वर्णनं। भावी पुत्रः भवति कुमारस्वामी इति सूचनया अष्टावेव सर्गाः कालिदासेन लिखिताः इति मल्लिनाथसूरिः व्याख्यानचक्रवर्ती केवलम् 8 सर्गान् एव व्याख्यानं करोति। 9 सर्गादारभ्य 17 सर्गपर्यन्तं नास्ति, मल्लिनाथसूरेः व्याख्यानं नास्ति। भाषापि किञ्चित् भिन्ना वर्तते। वर्णनमपि कालिदासवर्णनमिव न दृश्यते इति विमर्शकाः कथयन्ति, किन्तु तदनन्तरकथा वर्तते। कथा तु वर्तते किल, येन केन कालिदासेन लिखेत, अन्येन दासेन लिखेत, अस्माकं किं, कथा तु कथैव। 9 सर्गायां किं भवति, पार्वती परमेश्वरयोः रात्रिक्रीडावर्णनं। तदा देवताः किं कुर्वन्ति, अग्निं गत्वा, हे अग्ने, इदानीं पार्वती परमेश्वरयोः विवाहः सञ्जातः, त्वं रहस्यतया अन्यत् रूपं धृत्वा किं कुर्वन्ति ते त्वया द्रष्टव्यमिति अग्निं प्रार्थितवन्तः। सः तदा अग्निः कपोतरूपं दृष्ट्वा पौरम्, अरे पार्वती परमेश्वरौ नूतन विवाह वधूवरौ एकान्ते वसतः तत्र गन्तव्यं वा, किन्तु अयम् अग्निः कपोतरूपं धृत्वा तत्र किमर्थं चेत् देवैः प्रेषितः। तत् पश्यतु, क्रुद्धः शिवः तस्य वीर्यम् अग्नेः उपरि एव पातितम् इति 9 सर्गः। तदनन्तरं 10 सर्गः। अग्निः किं कृतवान्, इदानीं यत्र कुत्रापि रहस्ये स्थित्वा पश्यन् इति कृत्वा जलाशये समुद्रे गत्वा जले स्थित्वा तत्रतः पश्यति। तदा क्रुद्धः शिवः तस्य वीर्यं समुद्रे अपातयत्। तत्रैव 6 कृत्तिकाः, यदा परमशिवस्य वीर्यं समुद्रे पतितं 6 कृत्तिकाः नीत्वा गर्भवत्यः सञ्जाताः। तासां षण्णां मातॄणाम् अपच्यतया 11 सर्गे तारकासुर हन्तुः कुमारस्वामेः जन्म भवति। तदनन्तरं 12 सर्गे देवाः सर्वे तं सेनापतिं सेनाध्यक्षं कुर्वन्ति। 13 सर्गे मातापितुः आज्ञां स्वीकृत्य तारकासुर विजयप्राप्त्यर्थं तत्र गच्छति। 14 सर्गे देवसेनायाः प्रयाणः। 15 सर्गे देवतानां राक्षसानां च युद्धं, परस्परयुद्धः। 16 सर्गे युद्धवर्णनं सर्वं। 16 सर्गं सर्वमपि दानव नाम राक्षसः, तेषां युद्धं वर्तते। 17 सर्गे कुमारस्वामी तारकासुरं मारयति, इन्द्राय स्वर्गराज्यं प्रददाति। तावत्पर्यन्तं तारकासुरः एव। तारकासुरं मारयित्वा स्वर्गराज्यम् इन्द्राय कुमारस्वामी ददाति इति अनया कथया कुमारसम्भव काव्यं समाप्तिं गच्छति। कालिदासेन 8 सर्गाः लिखेयुः अथवा 17 वयं द्रष्टुं न शक्यते,
किन्तु विमर्शकाः तदा कथयन्ति। रघुवंशादपि एतत् किञ्चिदपि न्यूनं नास्ति। पञ्चमहाकाव्येषु प्रथमश्लोकः सर्वैः ज्ञायते एव, हिमालयपर्वतवर्णनं। 20 श्लोकैः हिमालयपर्वतवर्णनं, केवलं 20 श्लोकैः। तदनन्तरं सः कथयति, पुत्रः वर्तते मैनाकः, तदनन्तरं पुत्री सञ्जाता पार्वती। विंटे भारतं विनाली, तिंटे गारेलु तिनाली, कंटे आडपिल्लनु कनाली। तत् सा सूक्तिः वर्तते। विंटे भारतं विनाली, तिंटे गारेलु तिनाली, कंटे आडपिल्लनु कनाली। तत्र पुण्यकार्यं भवति। पुत्रः भवति चेत् पुण्यं न भवति। धनं तत्र वरकट्नतया नीयते एव। धनं नीयते नाम पापमपि नीयते एव। किन्तु अत्र धनं दीयते। दानं धर्मस्य प्रथमलक्षणं दानं। धनं न दीयते चेत् पुत्र्याः विवाहः वैभवोपेत्यतया न भवति। नाम सर्वमपि पुण्यमयं वर्तते पुत्र्याः जन्मना। अत एव अवश्यं पुत्रिकया गृहे भवितव्यमिति शास्त्राणि कथयन्ति। यदा हिमालय मेना दम्पत्योः पुत्री सञ्जाता, तदा कालिदासः कथयति, प्रभा महत्या शिख एव दीपः। दीपः यदा प्रकाशं गच्छति नाम तत्र प्रभा कान्तिः भवेत्। कान्तिं विना दीपस्य को लाभः? दीपस्य महत्त्वं प्रभया एव भवति। प्रभा महत्या शिख एव दीपः। नाम यादृशी शिखा वत्ति प्रभा वर्तते तावत् दीपस्य महत्त्वं भवति। प्रभा महत्या शिख एव दीप्तः। त्रिमार्ग एव त्रिदिवस्य मार्गः। स्वर्गमार्गः वर्तते, तस्य शोभाकारकं गंगानदी वर्तते। त्रिमार्गा वर्तते, गंगा वर्तते इति कृत्वा स्वर्गस्य मार्गं प्रशस्तं सञ्जातं, प्रसिद्धं सञ्जातं, शुभं सञ्जातं। किमर्थमित्येत् गंगायाः स्थित्या संस्कारवत्येव गिरा मनीषी। पंडितः अपि संस्कारवतीं वाचं वदति चेत् सः पंडितः भवति। पंडितो भूत्वा असंस्कारभाषाम्, असंस्कारपदान्, अश्लीलपदान् यः कथयति सः, तस्य गौरवं न भवति। पंडितस्य गौरवं संस्कारवत्या वाण्या भवति। संस्कारवत्येव गिरा मनीषी। तथैव हिमालयः प्रसिद्धः पवित्रः सञ्जातः। किमर्थं? तया सपूतश्च विभूषितश्च। पार्वत्याः जन्मना सः पवित्रः सञ्जातः, अलङ्कृतः सञ्जातः। हिमालयस्य कृते पार्वती अलङ्कारः इति दुहितुः प्राधान्यं तत्र कथयति। कथं वर्तते पार्वती? दिनदिन चान्द्रमसीव रेखा। शुक्लपक्षे चंद्रलेखा दिनदिनं यदा प्रवर्धमानं भवति तथैव पार्वती अपि दिनदिन प्रवर्धमाना वर्तते। उन्मीलितं तूलिक एव चित्रं। यदा चित्रकारः तूलिकां नीत्वा, पेंटर हस्ते कुञ्चिकां नीत्वा चित्ररचनां करोति, सा पार्वती भवति। उन्मीलितं तूलिक एव चित्रं सूर्यांशुभिः भिन्नमिव अरविन्दं। कमलं कदा भवति? सूर्यकिरणानि तस्मिन् पतन्ति चेत् विकासः गच्छति। ब्लासम्ड लोटस् इस् लोटस्। तथैव
यौवनेन अस्माकं पार्वती सञ्जाता बभूव तस्याः चतुरस्रशोभि वपुः विभक्तं नवयौवनेन पार्वत्या प्रथममेव सुन्दरी यदा यौवनमागतं सूर्यरश्मिभिः कमलं यदा आह्लादकरं भवति तूलिकया चित्रितं चित्रम् आह्लादकरं भवति तदा पार्वती सञ्जाता इति पार्वतीं नखशिखपर्यन्तं तत्रतः आरम्भं करोति पादनखानि ताम्रवर्णानि सन्ति भूमौ स्थाप्यते चेत् तादृशसुकुमारो पादौ पार्वत्याः इति तत्रतः आरभ्य चमरीमृगाणां केशाः इव पार्वत्याः केशाः सन्ति नखशिखपर्यन्तवर्णनं 30 श्लोकैः हिमालयस्य कृते 20 एव तस्य पुत्र्याः कृते तु नायिका सा 30 श्लोकैः नखशिखपर्यन्तवर्णनं करोति अन्यत्र कथयति तस्मिन्नेव प्रथमसर्गे एव एतानि सन्ति अयाचितारं न हि देवदेवं यद्यपि हिमालयस्य मनसि वर्तते यदि परमेश्वरः जामाता भवति यः कोऽपि वा पिता तदेव वाञ्छति स्वपुत्र्याः अनुरूपः अनुकूलः सुन्दरः जामाता भवतु पतिः भवतु इति सर्वे पितरः सर्वाः मातरश्च तदेव वाञ्छन्ति हिमालयस्यापि वाञ्छा एकैव वर्तते यदि परमशिवः मम जामाता भवति मम दुहितुः पार्वत्याः करं गृह्णाति चेत् मम जन्म सफलं भवति इति मनसि वर्तते किन्तु स्वयं याञ्छनां न कृतवान् किमर्थमिति चेत् अभ्यर्थना भङ्गभयेन साधुः माध्यस्थमिष्टेऽपि अवलम्बते स्म इच्छा मनसि वर्तते परमेश्वरः मम जामाता भवतु अनुकूलः अनुरूपः महत्तमः परमैश्वर्यप्रदाता एतस्मात् अन्यः वरः एव नास्ति किन्तु सः हिमालयः तत्र गत्वा हे परमशिव मम दुहितरं पत्नीरूपेण स्वीक्रियताम् इति याञ्छनां न कृतवान् किमर्थमित्येत् सत्पुरुषाः अभ्यर्थना भङ्गभयेन अस्माभिः वाञ्छा प्रकटीक्रियते किन्तु ते मे स्वीकुर्युः अथवा न स्वीकुर्युः इति भयेन सः न प्रकटितवान् सः यत्किमपि वाञ्छते चेत् गत्वा याञ्छनां न करोति तस्याः फालभागे अदृष्टं भवति चेत् अवश्यं कल्याणं भवति इति धैर्ययुक्तः आसीत् अन्यत्र सः कथयति शिवः आगतः हिमालयं प्रति तपः कर्तुं हिमालयः एकं कण्डीशन् स्थापितवान् अत्र तपः कर्तुं शक्यते क्रियतां समीचीनमेव किन्तु मम पुत्री तव सेवां करोति तद् अङ्गीकर्तव्यं तदैव मया अनुमतिः दीयते इत्युक्तवान् शिवः उक्तवान् किमर्थमित्युक्ते तस्य जितेन्द्रियत्वे तस्य वर्तते मम मनः एतादृशः या कापि वा भवतु चलनं न भवति इति तस्य धैर्यमासीत् अत एव विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः धीराः धैर्यवन्तः के इति चेत् तत्र विकारस्य कारणं वर्तते हेतुः वर्तते किन्तु विकारं न प्राप्नुवन्ति ते एव धीराः अवकाशः न लब्धः इति कृत्वा अहं सत्यहरिश्चन्द्रः इति वक्तुं न शक्यते अवकाशः आगते अपि तस्य निबद्धताम् अत एव प्रत्यर्थीभूतामपि तां समाधेः शिवः जानाति 16 वर्षीया कन्या आगत्य
तपः साधकाय समीपे स्थित्वा तत् विघ्नकारकं भवति इति शिवः अपि जानाति। प्रत्यर्थीभूतामपि तां समाधेः शुश्रूषमाणां गिरिशः अनुमेने अङ्गीकृतवान् परमेशः। किमर्थमित्येत् मम धैर्यं वर्तते, जितेन्द्रियत्वं वर्तते, विकारहेतौ सति विक्रियन्ते येषां न चेतांसि तयेव धीराः। अत्र ईडी आगतं, तेन 100 कोटि 1000 कोटि, अन्ये कथितवन्तः वयं न तादृशः, अरे अवकाशः लभ्यते, एकेन आगत्य 1000 कोटि दीयते इति चेत् स्वीक्रियते वा न वा? तत् परीक्षायाम् उत्तीर्णो भवति चेत् तदा वक्तुं शक्यते। अवकाशः एव नास्ति इति कृत्वा अहं सच्चरिचन्द्र इति वक्तुं न शक्यते। किन्तु परमशिवस्य धैर्यं वर्तते, मम धैर्यं, मम जितेन्द्रियत्वं, या कापि वा भवतु सा सेवां करोतु नाम मम किम् इति। यद्यपि 16 वर्षीया कन्या तपसः कृते विघ्नकारणं भवति इति ज्ञात्वापि परमशिवः यदा हिमालयः स्वपुत्रीं सेवाय नियुक्तवान्, परमशिवोऽपि अङ्गीकृतवान् इति तत्र प्रथम एतानि 4-5 श्लोकाः अपि प्रथमसर्गतः एव। तदनन्तरं द्वितीयसर्गे इंद्रादिदेवताः ब्रह्मसकाशं गत्वा, हे ब्रह्मा, त्वया तारकासुरः सृष्टः, त्वयैव सृष्टः किल, अतः तस्य निर्मूलनं कथं भवति तदपि उच्यताम्। इत्थम् आराध्यमानोऽपि क्लिश्यापि भुवनत्रयं साम्येत प्रत्यपकारेण नोपकारेण दुर्जन। एषः दुर्मार्गः तारकासुरः सर्वान् कष्टं, सर्वेभ्यः कष्टं ददाति। अतः किं करणीयं? न केवलम् एकस्मिन् लोके, भुवनत्रये, भुवनत्रयं नाम भूर्भुवस्वः, उपरि लोकानि, अधोलोकानि, अस्माकं भूलोकः, त्रिसृषु लोकेषु अपि। अतः किं करणीयम्? उपकारं न कर्तव्यं, तस्य कृते अपकारः करणीयः। इतः सदैत्यः प्रापश्रीः नेत्र एवार्हति क्षमं। तदा ब्रह्मा उक्तवान्, किं वक्तव्यम् इन्द्रादिदेवताः? विषवृक्षोऽपि संवृज्य, अत्र वर्तते, स्वयं छेत्तुम् असाम्प्रतम्। गृहे वृक्षः स्थापितः, सः वृषवृक्षः इति ज्ञातः, विषवृक्षः। यदा ज्ञातं तदा उन्मीलनं क्रियते वा? न, मया पोषितः, मया वर्धितः, मयैव जन्म दत्तं, तस्य विनाशं कथं कर्तुं शक्यते? अतः मया कर्तुं न शक्यते। विषवृक्षोऽपि संवृज्य स्वयं छेत्तुम् असाम्प्रतम्। विषवृक्षमपि गृहे स्थापयित्वा यः प्रत्यहं जलं दत्त्वा तं वर्धापयति, तस्य उन्मीलनं न करणीयं। विषवृक्षमपि, सः राक्षसः विषवृक्षसदृशः, किन्तु मया एव वराणि दत्तानि, अतः मया तस्य उन्मूलनं न करणीयम्। एषः धर्मः न भवति। अतः पार्वती परमेश्वरयोः पुत्रेण तस्य निर्मूलनं भवितुं शक्यते, तत्र प्रयत्नं क्रियताम् इति इन्द्रादिदेवताः प्रति ब्रह्मा, चतुर्मुखः ब्रह्मा वदति। तदनन्तरम् इन्द्रः मन्मथम् आह्वयति। यदा मन्मथः आगतः, तावत्पर्यन्तं पादोपरि पादे संस्थाप्य, इन्द्रः किल, प्रभुः किल, तत्र आसीत्। किन्तु यदा मन्मथः आगतः, तेन सह उपकारः प्राप्तव्यः, नो चेत् कष्टं भवति। अतः एकवारं झटित्येव, यदा मन्मथः आगतः, झटित्येव पादस्य उपरि पादं नीचैस्तां संस्थाप्य उत्थाय, इन्द्रः कः, त्रिलोक अधिपतिः, मन्मथस्य अभ्युत्थानं कृत्वा, नमस्कारं महोदय, आगम्यताम्
इति स्वयम् आसनं दत्वा त्वया किञ्चिदुपकारः करणीयः इति तं प्रार्थयति इति तत्र। तदनन्तरम् इन्द्रः तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा कुर्यां हरस्यापि सः। तदा यदा एतादृशं गौरवं प्राप्तं तदा मन्मथः अपि मया चिन्तितम् एतावत्पर्यन्तम् अल्पः इति। इन्द्रोऽपि मां दृष्ट्वा आसनादुत्थाय अरे स्वागतं रे मन्मथः इति माम् आहूय मां प्रथमं सिंहासने उपविश्य तदनन्तरं सः उपविशति। नाम मयि तादृशं सामर्थ्यं वर्तते इति ज्ञात्वा सः उक्तवान्, हे इन्द्र, यत्किमपि वा भवतु अहं कर्तुं समर्थः। किमुक्तवान् नाम तव प्रसादात्, हे इन्द्र, तव अनुग्रहात् कुसुमायुधोऽपि, मम आयुधानि ब्रह्मास्त्रं वायव्यास्त्रम् एतादृशं नास्ति, कुसुमायुधः पुष्पायुधोऽहं। किन्तु एकं मधुं सहायं लब्ध्वा, मधु नाम वसन्तः, मधुमाधवौ इति वसन्त चैत्रवैशाखौ, केवलं मम मन्त्री वसंत ऋतुं नीत्वा, हे इंद्र, पिनाकपाणेः शिवस्यापि धैर्यच्युतिं तपसः कृते प्रसिद्धः पिनाकपाणिः, तादृश पिनाकपाणे अपि धैर्यस्य नाशं भङ्गमहं करोमि इति यदा उक्तवान् तत्क्षणमेव इन्द्रः तदेव करणीयं भवता, तदर्थमेव अहम् आहूतोऽस्मि, पिनाकपाणेः धैर्यच्युतिः करणीया। अथ तदेव तत्रैव वर्तते, हिमालयपर्वते वर्तते, नायिका तत्रैव वर्तते, नायकः तत्र वर्तते, तयोः समागमः करणीयः इति चेत् वसंत ऋतुं नीत्वा हिमालयम् आगत्य तत्र सर्वाः लताः पुष्पिताः फलिताः सर्वाः सरसः जलयुक्ताः, जलेषु कमलानि, कमलेषु षट्पदाः, तत् आह्लादकरं सञ्जातं। तत्र एकः कर्णिकारपुष्पः वर्तते, कर्णिकारः దాన్ని ఏమంటాం మనం తెలుగులో? కర్ణికార పుష్పం ఎంతో అందంగా ఉన్నా అనే రాశారు తెలుగులో కూడా, ఇంగ్లీష్లో వచ్చి నేను చెప్తాను, మళ్ళీ చెప్తాను. బహు సుందరం కర్ణికార పుష్పం, సువర్ణం వర్తతే, బహు సుందరం, కింటు తస్య వాసనా నాస్తి. సువర్ణస్యాపి యది కదా మంచి సువాసన ఇస్తే ఎంత బాగుండేది. చెరుకు గడకు కూడా ఒక పండునిస్తే బ్రహ్మదేవుడు ఏం చేస్తాడంటే, ఇగో ఇది కాంట్రాస్ట్ చేస్తాడు, మ్యాచింగ్ చేయడు, ఒకటి ఇస్తే ఒకటి మైనస్ చేస్తాడు. అందమైన కర్ణికార పుష్పం నిర్మీయ నిర్గంధకం అకరోత్. వర్ణప్రకర్షే सर्वे वर्णाः सन्ति, इट इज विथ ऑल द कलर्स, कर्णिकारं धुनोति निर्गन्धतया स्मचेत, किन्तु तस्य गन्धः प्रायेण सामग्र्य विधौ गुणानां पराङ्मुखी विश्वसृजः, विश्वसृजः विश्वस्रष्टा ब्रह्मणः प्रवृत्तिः एवमेव वर्तते, कांट्रास्ट वर्तते इति कर्णिकारपुष्पं गन्धहीनं निर्मितमिति ब्रह्माणं प्रति तत्र वदति. हिमालयः इदानीं सुन्दरहिमालयः सञ्जातः, प्रकृतिः परिवर्तिता, न केवलं मानवाः, पशवः पक्षिणश्च मनसि आन्दोलनं प्रापयन्तः शृङ्गाररसनिमग्नाः सञ्जाताः. तत्र कालिदासः कथयति, मधुद्विरेपः कुसुमैकपात्रे, एतदपि अलङ्कारशास्त्रेषु सर्वत्र उदाहरणतया दीयते.
पपौ प्रियां स्वाम् अनुवर्तमानः शृंगेण च स्पर्श निमीलिताक्षिं मृगीं अकण्डूयत कर्णसारः। हरिणः हरिणीम् अनुवर्तमानः शृंगारचेष्टां करोति। द्विरेफः भ्रमरः कुसुमपात्रे मधुं पिबन् प्रियायै मधुं ददाति इति। तत्र मन्मथ आगमनेन न केवलं मानवेषु न केवलं देवतासु पशुषु पक्षिषु सर्वत्रापि परिवर्तनं सञ्जातमिति वर्णयति। तदनन्तरं यदा पार्वती नाम यदा अनेन बाणं स्थापितं मन्मथः भस्मावशेषः सञ्जातः। तदा पार्वती अचिन्तयत् तपसा लभ्यः परमशिवः अन्यैः कारणैः न लभ्यते, तपः करणीयं, घोरतपः करोमि, आकुलु अलमुलु पर्णान्यपि अहम् आहारतया न स्वीकरोमि। माता वदति तु मा तपो मास्तु इति कथयति। मातुः हृदयं सुकुमारतरं भवति। दुहितुः कष्टं भवति इति कृत्वा सा कथयति हे पुत्री मा तपः मा कुरु इति वदेत्। किन्तु यदा पार्वती तपः कर्तुम् आरब्धा तां द्रष्टुं ऋषयः सर्वे अत्र आगताः। अस्माभिः तपः कृतं किन्तु एतादृशतपः अस्माभिः न कृतः, अस्मभ्यमपि अधिकं तपः इयं पार्वती करोति इति कृताभिषेकं हुतजातवेदनं त्वगुत्तरा संगवतीम् अधीतिनीं दिदृक्षवः तां ऋषयः पार्वतीं कन्यां षोडशवर्षीयां कन्यां बालिकां द्रष्टुं वृद्धाः ऋषयः सर्वे अभ्युपागमन्। तत्र कालिदासः कथयति न धर्मवृद्धेषु वयः समीक्षते। सा धर्मवृद्धा तपोवृद्धा सा, तत्र वयः कारणं न भवति। कीदृशं तपः कृतवती तत्र तत् गणना करणीयं, वयः कीदृशी इति न द्रष्टव्यमिति कथयति। सा तपः करोति, तदा कपटब्रह्मचारिरूपेण परमशिवः आगत्य हे पार्वती परमशिव अरे अन्येषां कृते अन्यं यत्किमपि सुन्दरं पुरुषं मन्मथं वा चन्द्रं वा अन्ये बहवः सन्ति किल सुन्दर असुन्दरं किमर्थं वाञ्छसि? वृक्षः यदा श्मशाने भवति चेत् अपवित्रं भवति इति कथ्यते। श्मशानवासी सर्वदा तत्रैव भवति, तं किमर्थं वाञ्छसि पार्वती इति कपटब्रह्मचारी अपेक्षते साधुजनेन वैदिकी श्मशानशूलस्य न यूपवत्क्रिया। श्मशानवृक्ष इव परिहरणीयः इति कथयति। अलोकसामान्यमचिन्त्य हेतुकं द्विषन्ति मन्दाः। सा उत्तरं ददाति अरे मूर्खा त्वं किं जानासि परमेश्वर कृते? अलोकसामान्यं, सः लोकसामान्यः न भवति। परमशिवः एक एव तस्ते रुद्रः, दट्स् आल्, one only, that's all. तादृशः अन्यः कोऽपि नास्ति। परमशिवः सः अलोकसामान्यम् अचिन्त्य हेतुकं द्विषन्ति मन्दाः। तस्य माहात्म्यम् अज्ञात्वा तादृशाः मूर्खाः एवं प्रलपन्ति। अरे त्वं किं न जानासि तस्य कृते? इन्द्रोऽपि ऐरावतेन आगच्छन् यदा परमशिवं वृषभारूढं
परमशिवं पश्यति ऐरावत गजात् अधो आहूय परमशिवाय नमस्कारं करोति। ऋषयोपि यदा परमशिवं व्याघ्रचर्माम्बरधरं पश्यन्ति सर्वेपि आगत्य तस्य पादयोः पतन्ति। कर्पूरगौरः करुणावतंसः यत्किमपि वाञ्छति सर्वेषामपि भक्तानां कृते अष्टैश्वर्यप्रदायकः केवलं परमेश्वरः एव भवति। हे ब्रह्मचारी, त्वया विवादं किं करणीयं? मूर्खस्य समीपे प्रलापः किमर्थं? समय व्यर्थः भवति। अलं विवादेन यथा श्रुतः त्वया तथाविधः तावदशेषमस्तु वः। त्वया यत् श्रुतं त्वया तादृशमेव ज्ञानं भवतः अल्पं ज्ञानं वर्तते। अहं न जानामि परमशिवः कः इति। ममात्र भावैकरसं मनस्थितं न कामवृत्तिः वचनीयमीक्षते। मम हृदयन्तु मम मनस्तु नान्यं पश्यामि नान्यं विवाहं करोमि परमशिवमेव विवाहं करोमि इति कथयन् तत्र सखी वर्तते। सखीं प्रति कथयति, हे सखी, व्यर्थेन अनेन मूर्खेण यः कुन्देटिकु मूडु काळ्ळु इति मूर्खतया वदति तं प्रति समयं किमर्थं व्यर्थः करणीयः? निवार्यतामाळि किमप्ययं वटुः। पुनः वटुः एकैकं कथयति, सः निवारणं करोति, पुनः सः अन्यं निन्दां तदा कथयति, अयं पुनः तत्र वक्तुमिच्छति, अवकाशः किमर्थं दातव्यम्? अस्माभिरेव अत्र गन्तव्यं, तत् समीचीनं किल? किमर्थम् अनेन एकं गच्छति, अहम् एकं गच्छामः? वाग्विवादं किमर्थं? दूराद् स्पर्शनं वरं। तस्य अभिप्रायः तस्य अभिप्रायः, मम अभिप्रायः मम अभिप्रायः। एतं त्यक्त्वा, हे सखी, अयम् अन्यत् किमपि वक्तुमिच्छति, अत एव मुखमपि विकासं कुर्वन् वर्तते, ततः पूर्वमेव वयं गच्छामः इति। निवार्यतामाळि किमप्ययं वटुः पुनः विवक्षुः वक्तुमिच्छुः वर्तते। स्फुरित उत्तराधरः, अस्य उत्तर अधरोष्ठः कम्पितः वर्तते। न केवलं यो महतोवभाषते शृणोपि तस्मादपि यः पादभाक्। ये सखी, किमर्थमहं कथयामि इति चेत्, यः निन्दां करोति सः पापभाग् भवति। यः निन्दां शृणोति सोऽपि पापं स्वीकरोति, पापम् आगच्छति तस्य कृतोपि। अतः शिवनिन्दा यत्र क्रियते अस्माभिः न स्थातव्यं। सखी, अत्र ता दूरं गन्तव्यम् इति यदा सा सखीं नीत्वा पार्वती कपटब्रह्मचारिता किञ्चित् दूरं गच्छति आसीत्, तदा कपटब्रह्मचारी स्वनिजस्वरूपं परमशिवरूपेण अवतार्य पार्वतीं प्रति कथयति, हे पार्वती, परीक्षा मयैव कृता, त्वम् उत्तीर्णासि। अद्य प्रभृति अनवतांगी तव अस्मि दासः। परमशिवः कथयति, हे पार्वती, तव दासः अस्मि। क्रीतः तपोभिरिति वादिनि चन्द्रमौळौ त्वया तपोरूपधनेन मां क्रीतवती, तादृशं तपः कृतवती। अह्नायसा नियमजं क्षममुत्ससर्ज क्लेशफलेन हि पुनर्नवतां विधत्ते। कीदृशापि कष्टः क्रियते चेत् यदि फलम् आगच्छति चेत् तत् क्लेशः अस्माभिः विस्म्रियते। तदेव एतादृशघोरं तपः कृतः, किन्तु यदा परमेश्वरः एव साक्षात् प्रत्यक्षीकृतः तदा पार्वत्याः श्रमः सर्वं श्रमः अपनीतः। ताम् अगौर तदनन्तरं सा उक्तवती, एकमेव उक्तवती, मम पिता हिमालयः तं पृच्छता, यदि मम पिता अङ्गीकरोति तदेव क्रियते इति कथयति। सा तत्रतः निष्क्रान्ता। तदनन्तरं सप्तर्षीन् एषः आहूतवान्, हे सप्तर्षयः, तदा
अरुन्धती अपि किमर्थं भर्तारं विना अरुन्धती न वसति, सोऽपि अरुन्धतीं विना न भवति। अतः अरुन्धती अपि तत्र आगतवती। ताम् अगौरवभेदेन न दृष्टवान् परमशिवः। अहं सप्तर्षीनेव आहूतवन्तः, किमर्थं तस्य पत्नी आगता, अरुन्धती किमर्थम् आगता इति अगौरवं न दत्तवान्। गौरवं यदा ऋषयगौरवं दत्तम्, अरुन्धत्यै अपि तादृशं गौरवमेव दत्तं। मुनींश्च अपश्यदीश्वरः स्त्रीपुमान् इत्यनास्थैः वृत्तं हि महितां सुतां। सत्पुरुषाणां वृत्तं कीदृशमिति द्रष्टव्यं, किन्तु स्त्री वा पुरुषः इति न द्रष्टव्यं भवति। अरुन्धती दर्शनं नाम विवाहे अरुन्धती दर्शनम् अवश्यम्, अरुन्धती दर्शनं सञ्जातं नाम विवाहः अवश्यं भवति इति, एतत् कल्याणसूचकं भवति इति कालिदासः कथयति। तत्सम्भावितमात्मानं बहुमन्यामहे वयं प्रायः प्रत्ययमादत्ते स्वगुणेषु उत्तमादरः। अरुन्धती वसिष्ठौ आदिदम्पतौ दृष्ट्वा, हे मातः, एतत् विवाहप्रयत्नः पुरुषैः न क्रियते, स्त्रिया तत्र प्राथमिकतया गन्तव्यम्। अतः त्वया एव तत्र मम सङ्कल्पः तत्र निवेदनीयः इति। तद्दर्शनात् अभूत् शम्भोः भूयान् च आरार्थमादरः। क्रियाणां खलु धर्माणां सत्पत्न्यः मूलकारणम्। धर्मक्रियाणां मूलकारणं पत्नी भवति। पत्नीवतः एव धर्माचरणे अधिकारः भवति। पत्नी नास्ति चेत् ब्रह्मचारिणः अवकाशः नास्ति, वानप्रस्थस्यापि सन्यासिनः अवकाशः एव नास्ति। षट्कर्माणि कर्तुं पत्नी सहितः एव। अतः पत्नी धर्मस्य मूलकारणं भवति। आर्यापि अरुन्धती तत्र व्यापारं कर्तुमर्हति। शिवः कथयति, आर्या अरुन्धती, त्वया एव एष व्यापारः करणीयः, वसिष्ठः न। एतादृशानां विवाहविषये स्त्रीणाम् अग्रगामित्वं भवति। यदि त्वं कथयति चेत् तस्याः माता मेना अङ्गीकरोति, तस्याः अङ्गीकारः आवश्यकं। प्रायेण एवं विधे कार्ये पुरन्ध्रीणां प्रगल्भता, स्त्रीणां प्रागल्भ्यं भवति इति कथ्यते। तदनन्तरं ते हिमवतः पर्वतं प्रति तत्र गच्छन्ति। तत्र गत्वा एकमेव कथयन्ति, हे हिमालय, पदेन सह अर्थं संयोजय, अर्थेन सह पदं संयोजय। पार्वती परमेश्वरं विना समग्र नास्ति, परमेश्वरोऽपि पार्वतीं विना समग्रः न भवति। इकार बीजं भवति चेदेव शिवः भवति। यदि शिवे इकारः शक्तिबीजं नास्ति चेत्, अतः तस्य पूरणं क्रियतां। तमर्थमिव भारत्या, अर्थं भारत्या इव, अर्थं पदेन इव सुतया योक्तुमर्हसि। हे हिमालय, त्वत्पुत्रिकां तस्मै दीयतां। पद अर्थाभिवौ समग्रौ भवतः। अशोच्या हि पितुः कन्या तद्भर्तृप्रतिपादिता। तादृशानां हस्ते कन्या दीयते चेत् पितरः सन्तोषम् अधिगच्छन्ति। अतः ओमिति अङ्गीकारं सूच्यतां, यथा शीघ्रं विवाहं क्रियताम् इति। सप्तर्षयः अरुन्धती सहिताः हिमालयं, तदा पार्वती तत्रैव वर्तते। एवं वादिनि देवर्षौ ये सप्तर्षयः एवं कथयन्ति, तदा तत्रैव स्थित्वा पार्श्वे पितुरधोमुखी लीलाकमलपत्राणि गणयामास पार्वती। तदा हिमालयः ओमिति अङ्गीकारं न कृतवान्, यद्यपि परमशिवः सा वाञ्छति, किन्तु पत्न्याः मुखं दृष्टवान्। मेना, तव अभिप्रायः कः?
శైలః సంపూర్ణకామోపి మేనాముఖం ఉదైక్షత. యదా సప్తర్షయः కథితవంతः తవ పుత్రీం శివः వాంఛతి ఇతి తదా హిమాలయः పత్న్యాः ముఖం మేనాయాः అభిప్రాయం జ్ఞాతుం. नाम कीदृशी उदात्त भावना. केवलम् एकेन भर्त्रा एव न, तस्यापि अनुमोदः अङ्गीकारः. यदि सा अङ्गीकरोति तदेव करणीयम्. प्रायेण गृहिणीनेत्राः कन्यार्थेषु कुटुम्बिनः. माता अधिकं जानाति दुहितुः हृदयं कीदृशमिति, अतः तस्याः मुखं दृष्टवान् इति कथयति. కోటి శివపురాణంలో శివుడు పెళ్లివారు వస్తుంటే మేరాదేవి నారదుని అడుగుతుంది. అంటే ఎవరు శివుడిని నాకు చూపించు అంటే నేను కావాలని ఆమె నేర్పించాలని ఒకసారి కోటి ముఖల్లాగా ఒకసారి అది లేదు. కానీ ఇంకొక పురాణంలో ఉంది, నారదుడే విష్ణుమూర్తిని అడుగుతాడు, ఇక నేను కూడా పెళ్లి చేసుకోదలుచుకున్నాను, ఇంకా ఎన్ని రోజులు ఈ ఒంటి పోరాటం కాస్త. అందులో ఆ రాణి స్వయంవరం కూడా అయిపోయింది, స్వయంవరం ప్రకటించేసింది. కాస్త నువ్వు నీ ఆశీర్వాదం ఎంతైనా నువ్వు లోకానికంతా నువ్వే కదా, అంతే కదా, కాస్త నీ అనుగ్రహం ఉంటే బాగుంటుంది అని విష్ణువుని ప్రార్థిస్తాడు. ప్రార్థించిన అంటే నీలాంటి రూపం అనే ఉద్దేశంలో హరి రూపాన్ని నాకు ఇవ్వవలసింది అని ఈయన అడుగుతాడు. ఈయన మంచి హరి అంటే విష్ణు అనే అర్థంలో ఈయన అడిగాడు. ఆయన తథాస్తు అన్నాడు. హరి శబ్దానికి గుర్రం అనే అర్థం ఉంది. అయ్యేవారు కదా అక్కడ ఆ స్వయంవరానికి పోయి ఈయన అనుకున్నాడు, ఇక అయిపోయింది, నేను విష్ణుమూర్తిలాగా పోతే ఇక అయిపోయింది, ఆటోమేటిక్గా ఆమె వచ్చి నా మెడలో, అంతే కదా, విష్ణుమూర్తి వచ్చాడంటే ఇంకెవరైనా సెకండే లేదు కదా, అద్వితీయ అని ఇతను పోయేవరకల్లా అతను అన్నది హరి అన్నాడు, హరి అయింది, గుర్రం అయింది. ఇక్కడ వచ్చేవరకల్లా అందరూ చూసి నవ్వుతున్నాడు. కోతి రూపంలో అయింది. అయినాక వచ్చి మళ్ళీ విష్ణుమూర్తికి వచ్చి నన్ను ఏదో పెళ్లి చేసుకుందామని, నేను నిన్ను మంచి పడితే నాకు కాకుండా చేసావు కాబట్టి ఇక నీకు కూడా ఇచ్చావు కాక, అందుగురించే సీతతో వియోగాన్ని పొందాడు అని. ఇది మాత్రం ఆ నారదుని యొక్క శాపముతోనే అయింది ఇతనికి అనేది దాంట్లో రామాయణం కథలో ఇది కూడా ఒకటి కారణం. 14 సంవత్సరాలు సీత నుండి మళ్ళీ వచ్చిన తర్వాత ఏదో 2 years కూడా లేరు, కొన్ని సంవత్సరం కొన్ని రోజులు అంతే, మళ్ళీ పోవడమే. ఎందుకంటే ఈ నారదుని శాపం ఉంది అని ఇక్కడ కథలు కలుపుతుంటారు. ఓం ఇక్కడికి ఆపేస్తాం, ఎందుకంటే సమయ పాలనం మర్యాద భవతి. ఓం సహనా భవతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. शान्ति शान्तिः. స్కూల్లో చెప్తున్నారు.